अस्तु, वर्गस्य प्रारम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। आगतानां सर्वेषां स्वागतं करोमि। सम्प्रति कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमस्य सर्गस्य अध्ययनं प्रचलन् अस्ति। एतावत्पर्यन्तम् एकसप्ततिनां श्लोकानाम् अध्ययनं वयं कृतवन्तः। गतवर्गे सप्तति तथा सप्तति एकसप्तति अनयोः श्लोकयोः अध्ययनम् अस्माभिः कृतम्। तया हीनं विधातर्मां कथं पश्यन्न दूयसे, सिक्तं स्वयमिव स्नेहाद् वन्ध्यमाश्रमवृक्षकम्। दिलीपः निस्सन्तानः अस्ति। अतः वसिष्ठं प्रति वदति, हे विधातः वसिष्ठः, वसिष्ठ, यथा आश्रमे जलस्य सेकेन संवर्धितः वृक्षः फलरहितः अस्ति चेत् शोचनीयः भवति, तथा एव स्वकृपया संवर्धितम् अपि मां दिलीपं पुत्रेण हीनं दृष्ट्वा भवान् कथं न दुःखी भवति इति सप्ततितमे श्लोके दिलीपः वदति। एकसप्ततितमे श्लोके सन्ततेः अभावात् असह्यपीडा जाता इति अपि निवेदयति। असह्यपीडं भगवन् रूढमन्त्यम् अवेहि मे, अरुन्तुदमिवालानम् अनिर्वाणस्य दन्तिनः। मया मम पीडा असह्या अस्ति, यतोहि अहं पितॄणां न मोक्तुं शक्नोमि। अतः इति त्वं जानीहि मम परिस्थितिः कथं भवति यदा अनिर्वाणस्य दन्तिनः कृते आलानम् इव अरुन्तुदति इति अर्थे यदा गजः स्तम्भेन सह अर्ज्वा बद्धः भवति, अनेन सह स्नातुं न शक्नोति, तादृशी पीडा अहमपि अनुभवामि। पितॄणां मम कृते अपि आलानम् इव भवति। अहमपि अरुन्तुदामि इति दिलीपः वदति। इदानीं एकसप्ततितमे श्लोके इति उक्तं, येन प्रकारेण स्नानरहितस्य गजस्य कृते मर्मस्थानस्य पीडकः हस्तिस्तम्भः भवति, तथैव अहं दिलीपः पितृकं ऋणं त्यक्तुं न शक्नोमि इति अस्माभिः गतकक्ष्यायां दृष्टम्। अद्य श्लोकद्वयं त्रयं वा वयं स्वीकर्तुं शक्नुमः। समयः भविष्यति तादृशमेव। दृश्यते वा? राम राम महोदय। राम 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 महोदय। राम राम।
असह्यपीडातः तं मोचयितुं वसिष्ठ एव समर्थः इति दिलीपः वदति। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकुणान्दुरापेऽर्थे त्वदधीना हि सिद्धयः। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकुणान्दुरापेऽर्थे त्वदधीना हि सिद्धयः। तस्मात् इत्युक्ते तस्मात् कारणात् एव अहं वदामि, यथा भवान् तो जानाति एव, अहं तस्मात् मुक्तः भवामि इति किमपि त्वया करणीयम् इति दिलीपः वदति। संविधातुम् इत्युक्ते कर्तुं। भगवान् भवान् शक्तः असि, भवान् शक्तः अस्ति इति कर्तुं, यथा अहं तस्मात् ऋणात् मुक्तो भवामि इति। हि केन कारणेन इति दिलीपेन उक्तं। हि पूर्वस्मिन् काले अपि यथा यथा ये इक्ष्वाकु राजानः मम पितरः सन्ति, अस्माकं कृते किमपि दुष्करं कार्यम् अभवत्, तेषां सर्वेषां कार्याणां सिद्धयः भवान् एव सिद्ध्यति इति, त्वदधीनाः हि सिद्ध्यति, सिद्धयः अस्ति सन्ति इति दिलीपः वदति। अतः अहं निष्फलः अस्मि, तस्मात् अपि मां मोक्तुं भवान् एव शक्नोति इति वदति। साधारण सरलः एव श्लोकः अस्ति। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकुणान्दुरापेऽर्थे त्वदधीना हि सिद्धयः। इदानीं पदच्छेदः कः करोति? अन्म्यूट् भूत्वा वदतु। अहं करोमि वा? हम्म, प्रयत्नं करोमि वा हा महोदय? करोतु। आम्। अहं प्रथमं पठामि एकवारं। हम्म, तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे तदधीना हि सिद्धयः। उत्तमम्। हम्म, पदविभागः। तस्मात् उच्ये यथा तात संविधातुं तथा अर्हसि इक्ष्वाकूणां हम्म, दुरापे अर्थे। दुरापे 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 अर्थे अर्थे। सम्यक्। आम्। तत् अधीना हि सिद्धयः। उत्तमम्। सन्धिविषये वदति वा? अहं प्रयत्नं करोमि महोदय। तस्मान् मुच्ये। तस्मात् मुच्ये नास्ति अत्र। तस्मात् ओ मुच्ये क्षम्यतां। तकारः। तस्मात् मुच्ये। तत्र परसवर्णसन्धि न। हम्म, तस्मात् मुच्ये। हम्म, पर पर वा पूर्व न। एतत्तु अनुनासिकसन्धि। तस्मात् अनुनासिकसन्धि। उच्ये हम्म, यथा तात संविधातुं तत्र अनुस्वारसन्धिः हम्म, तथा अर्हसि सवर्णदीर्घः सन्धिः इक्ष्वाकूणां अनुस्वारसन्धि दुरापे अर्थे पूर्वरूप पूर्वरूप संधि हाँ। तद अधीना जस्तो संधि हम्म। हि सिद्धयः। धन्यवादः। इतोपि एकः आम्। सन्धिः अत्र अस्ति। अ, संविधातुम् इक्ष्वाकुणां आम् दुरापे अर्थे तत्र सन्धिद्वयम् अस्ति वा?
तत् अधीनां तत्स्थः। अत्र अत्र एव अस्ति। आम् तदधीना हि विसर्गस्य न विसर्गस्य विसर्गस्य लोपः। विसर्गस्य लोपः। उत्तमम्। अत्र धन्यवादः। पश्यतु। सर्वं तस्मात् विष्णु। अधिकं मुच्ये अनुनासिकसन्धिः तथा अधिकम् अर्हसि सवर्णदीर्घसन्धिः दुरापे अधिकम् अर्थे पूर्वरूपसन्धिः त्वत् अधिकम् अधीना जष्ट्वसन्धिः त्वदधीनाः अधिकं हि विसर्गस्य लोपः। अस्तु। सामान्यार्थ यथा मया उक्तं। हे पूजनीय वसिष्ठ, यथा अहं पितॄणात् मुक्तः भवामि तथा उपायं कुरु। यतहि इक्ष्वाकुवंशे उत्पन्नानां राज्ञां दुष्कराणाम् अपि कार्याणां सिद्धिः तव अधीनाः। अर्थात दुस्साध्यम् अपि गुरोः कृपया साध्यम् आसीत् इति दिलीपः वदति। हे गुरो वसिष्ठ, अहं पितॄणात् मुक्तः कथं भवेयम् इति उपायं सूचयतु। पुत्रप्राप्तिं विना पितॄणात् मुक्तिः नास्ति। यतः इक्ष्वाकुवंशीयानां राज्ञां यत् किमपि असाध्यमासीत् तत् भवतः कृपया एव सिद्धं भवति स्म। दुष्कराणाम् अपि कार्याणां सिद्धयः तव आयत्ताः इत्युक्ते अधीनाः सन्ति। अतः मम असाध्यम् अपि कार्यं भवतः कृपया साध्यं भवति इति मम दृढविश्वासः। सरलश्लोकः अस्ति। द्विवारं वा वयं तस्य पारायणं कुर्मः। एकमेकं कृत्वा यः वक्तुमिच्छति कृपया वदतु। अन्म्यूट् भूत्वा वदतु। पुनः म्यूट् कुर्वन्तु। अहं केयूर् वदामि। महोदय। केयूर् महोदय। धन्यवाद महोदय। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे त्वदधिना हि सिद्धयः। पुनः एकवारं। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे इक्ष्वाकूणां दुरापेर्थे तवर्ग अस्ति खलु। नकारः भवति। इक्ष्वाकूणां दुरापेर्थे त्वदधिना हि सिद्धयः। उत्तमम्। धन्यवाद। कृष्णप्रिया प्रकृति स्वागतम्। नमस्ते महोदय। नमस्ते। तस्मान्मुच्ये यथा तात संविधातुं तदार्हसि इक्ष्वाकूणां दुरापेर्थे त्वद त्वदधीना हि सिद्धयः। संविधातुं तथार्हसि। महोदय। संविधातुं तथार्हसि। अत्र अनुस्वारस्य नकारः उच्चारः भवति। यतोहि तवर्गस्य त अस्ति खलु। अत्र तवर्गस्य वर्णः अस्ति। संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे। अत्रापि दकारः अस्ति। तवर्गस्य पञ्चमवर्णः उच्चारणं भवेत्। इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः। अहं वदामि महोदय। सुब्बाराव महोदय वदतु। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः। उत्तमम्। अन्य कोऽपि वक्तुमिच्छति वा? अहं वदामि महोदय। वदतु। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे त्वद्धीना हि सिद्धयः। त्वदधीना। त्वदधीना हि सिद्धयः। इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः। इक्ष्वाकूणां इक्षा नास्ति। दुरापेर्थे इक्ष्वा इक्ष्वा इक्ष्वा।
इक्ष्वाकूणान् दुरापेर्थे त्वदधीना हि सिद्धयः। उत्तमम्। तर्हि सर्वे उक्तवन्तः खलु? अहं वदामि महोदय। सत्या भगिनी वदतु। नमो नमः। नमो नमः। तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणान् दुरापेर्थे त्वदधीना हि सिद्धयः। उत्तमम्। धन्यवादः। तर्हि अग्रे वयं सरामः। अन्वयार्थम् आङ्ग्लभाषायां तस्य अर्थः कः भवति? ओ फादर, तात इति यथा उक्तम्, ओ फादर, it is your responsibility or duty to do that by which I may be released from it. The Pitrunam. From when an object is difficult to attain to the descendants of Ikshvaku, the success depends upon you. Whatever the difficult job or difficult task we faced, or apad we faced in the past, you were the person who was helping us to come out of that situation. So this difficulty of mine is also has to be sorted by you. Anvayartha. Tata pitah पूज्यः, पूज्य अपि भवति। तस्मात् पैतृकात् दृणात् पितॄणात् यथा येन प्रकारेण मुच्ये अहं मुक्तः भवामि, तथा तेन प्रकारेण संविधातुं, संविधातुम् इत्युक्ते कर्तुम्, अर्हसि योग्य भवसि हि यस्मात् कारणात् यतः इक्ष्वाकूणाम्, इक्ष्वाकुकुले उत्पन्नानां दुरापे, दुःखेन आप्यते इति, दुष्प्रापे, अर्थे प्रयोजने त्वदधीनाः तव वसिष्ठस्य आयत्ताः सिद्धयः कार्यसाफल्यानि। एतस्मिन् कापि शंका अस्ति वा केवूर् महोदय? Bhavan, what is ayaptaha? What adhina means depending on you, yeah? Under your control. Okay. Where whatever the difficult job or difficult task or difficulties we had faced in the past, and you are the person responsible to bring us out from that difficulty, or if we had any difficult task to accomplish too, then you are the person who are helping us out in the past. So this is also a difficulty for me. You have to show me the way. It is like अत्र वाक्यविश्लेषणं विभक्ति पश्यामः। क्रियापदम् अर्हसि, भवन्ति इति अस्माभिः अध्याह्रियते, मुच्ये अपि अत्र क्रियापदम् अस्ति। विभक्तयः संबोधन प्रथमा तात, प्रथमा त्वम् इति अस्माभिः अध्याह्रियते, सिद्धयः त्वदधीनाः, अहम्, अहम् इति अध्याहारम्। पंचमी तस्मात्, षष्ठी इक्ष्वाकूणां, सप्तमी अर्थे दुरापे, अव्ययानि संविधातुं तथा यथा हि। एतानि पदानि विभक्तिषु भवन्ति। इदानीम् एकमेकं कृत्वा वयं चित्रमाध्यमेन तस्य अन्वयः कुर्मः। अत्र पश्यतु, अर्हसि, कः अर्हसि? त्वम् इति अस्माभिः अध्याह्रियते। वसिष्ठ त्वं करोषि इति, त्वम् अर्हसि, त्वं कर्तुम् अच्छसि, त्वं मोक्तुं शक्नोषि इति। कः अर्हसि? त्वम् अर्हसि। किं कर्तुम् अर्हसि? संविधातुं, कर्तुं। कथं संविधातुं? यथा मुच्ये तथा। So far as I am being released from that particular sin or pitru runam. Kasmat samvidhatum tasmat. So first anvaya will be he tata tasmat
यथा अहम मुच्ये तथा संविधातुम त्वम अर्हसि इति. We had taken tvam and aham as a adhyahara so that we can better understand the अन्वय. यथा अहम मुक्तो भवामि तथा तादृशमेव भवता क्रियते इति अर्थः. अस्मिन् सन्देहः नास्ति खलु? सरलः श्लोकः अस्ति अत्र. अत्र भवन्ति इति क्रियापदम् अस्माभिः अध्याह्रियते. किं भवन्ति? सिद्धयः भवन्ति. कथं? त्वदधीनाः इति सिद्धयः भवन्ति. कस्मिन् विषये? अर्थे. कीदृशे अर्थे? दुरापे. केषाम् अर्थे? इक्ष्वाकूणां दुरापेऽर्थे त्वदधीना हि सिद्धयः भवन्ति. हि इक्ष्वाकूणां दुरापे अर्थे सिद्धयः त्वदधीनाः भवन्ति. He is for nischayena because of the past, because we can say that just relating this to the past, because you have done similar thing in the past, so I am expecting this from you for me also. संपूर्ण अन्वय कथं भवति? हे तात तस्मात् यथा अहं मुच्ये तथा संविधातुं त्वम् अर्हसि तथा कर्तुं त्वम् अर्हसि. हि इक्ष्वाकूणां दुरापे अर्थे सिद्धयः त्वदधीनाः भवन्ति. अस्तु, व्याकरणंशः समासश्च वयं पश्यामः. तस्मात् एकमेकं कृत्वा वदतु इदानीं. तस्मात् कः वदति? भवानी महोदय वदतु. तस्मात् तस्मात् पंच यथा आदौ अन्तः वक्तव्यम्, अनन्तरं पुल्लिंग नपुंसकलिंग स्त्रीलिंग लिंग वक्तव्यम्, विभक्ति वक्तव्यम्, एकवचनं द्विवचने वा बहुवचने अस्ति इति वक्तव्यम्. अनन्तरं सकारान्त न न न न सर्वे एव प्रयत्नं क्रियमाणमस्ति अत्र. एतत्तु दकारान्त दकारान्त त्रिलिंगक न तस्मात् क्षम्यतां तस्मात् एतत्तु अव्ययः अपि नास्ति. पंचमी विभक्ति अस्ति. पंचमी विभक्ति पंचमी विभक्ति एकवचनं लिंग. अहं चिन्तयामि पुल्लिङ्ग एव. पुल्लिङ्ग परन्तु शब्द प्रातिपदिकं किम्? तस्मात् तस्मै तद् प्रातिपदिकं. दकारान्त शब्द सर्वनाम शब्द, तद् सर्वनाम शब्द. So you always keep this in mind, right? Ling, vibhakti, vachan and the pratipadikam. Pulling, striling, you have to keep it in mind. And the ending, whether it's a dakaranta, takaranta, akaranta, akaranta, ikaranta shabda, that you have to always identify which shabda it is. So it will be easier for you to study. It can be Napunsakalinga also, isn't it? Napumsaka api vaktum shaknoti. Because it can be either. Yes. Either. धन्यवादः. मुच्ये कृष्णप्रिया भगिनी वक्तुं शक्नोति वा? मुच्ये भगवद्गीतायां इति पदम् आगच्छति. मुक्तः भवामि.
आत्मनेपदी शब्दः अस्ति, परन्तु मुच्चे अकारान्त शब्दः वा? अत्र अकारान्तं न, अत्र क्रियापदमस्ति। अत्र क्रियापदमस्ति, अत्र अकारान्त आवश्यकता नास्ति। धातु किमस्ति, अनन्तरं कर्तरि कर्मणि वा लकारः भवति, प्रथम पुरुष, उत्तम पुरुष, मध्यम पुरुष इति वक्तव्यम्। पदानि शब्दः कामिनी भगिनी तिष्ठतु, अहं सम्यक् न जानामि। मुच् शब्दस्य धातु कुत्र पश्यतु, मुच् मुच्चरुरु मोक्षणे इति धातोः कर्मणि लट् लकार, आत्मनेपदी उत्तम पुरुष एकवचन, उत्तम पुरुष एकवचन, उत्तम पुरुष एकवचन, मुच् शब्द। कर्मणि लट् लकार। यथा अव्ययं येन प्रकारेण तात अकारांत पुल्लिंग शब्द संबोधन प्रथमा विभक्ति, तथा अपि अव्ययम तेन प्रकारेण। So these are avyayam, but there are all tadhitanta shabdah. Yatha tatha tena prakarena arhasi. इदानीं कामिनी भगिनी वदतु, अर्हसि। अर्हसि, अर्ह यानी योग्य होना, मध्यम पुरुष एक वचन, अर्ह धातु अर्हति इत्युक्ते मध्यम पुरुष एक वचन। उत्तमम्। अर्ह पूजायाम् इति धातोः कर्तरि लट् लकारे मध्यम पुरुषः एकवचन परस्मैपदी रूपम्। So as and when we are telling about the kriya padam, what you have to keep this in mind, that which is the dhatu, the original seed, when we can say dhatuhu for a kriya padam. As and when we are writing, so arha, when we are said arha, we say arha, but what is the meaning does it convey? So arha pujayam, so we are writing pujayam also. Arha pujayam iti dhatoho kartari lati ityukte lat lakare madhyam purushah ekvachanam. Then we have to say parasmipadi or atmanipadi. So when we are writing all these details, then only it is the complete details you are providing. पूजायाम किमर्थं किञ्चित् अर्हति पूजायाम् अपि भवति, अर्हतिं योग्यः भवति, स पूजार्हा, पूजा कर्तुं योग्यः, योग्या इति। So this is त्वं किं कर्तुम् अर्हसि, त्वं कर्तुम् इच्छति वा. When we are taking a particular dhatu, it conveys many meanings in different circumstances. So we have to check the particular meaning in what context which one is used. महोदय, तत्र अर्थमपि लेखितुम् आवश्यकं वा? लेखितव्यम्, आवश्यकम्, अस्माकं कृते आवश्यकं. So as and when we are doing that parayanam, or when we are writing this, so when I say arha, so we may get confused regarding the artha. So if I have read arha pujayam, so I immediately connect that yes, this is the word I am looking for. अस्तु। अर्ह यानी to deserve, ना? To deserve, yogya. इक्ष्वाकूणाम। महोदय, लटी बोले तो लट ना, लटा लट लकारे, लटी लट लकारे सप्तमी। ओके लट लकारे, ओके। अर्हसि समाप्तम्। इक्ष्वाकूणाम का वदति? इक्ष्वाकूणाम सरलार्थः, सरला अस्ति। उकारान्त पुल्लिंग, षष्ठी विभक्ति बहुवचन। उत्तमम्।
उकारांत पुल्लिंग षष्ठी विभक्ति बहुवचनम। अर्थे, केयूर महोदय, अर्थे अकारांत पुल्लिंग शब्द सप्तमी एकवचन। उत्तम। हि अव्ययम हेतुः यतः सिद्धयः। सिद्धयः का वदति, को वदति वा? सत्यासी भगिनी वदति वा? हाँ महोदय, सिद्धयः, सिद्धि, सिद्धिः इकारान्त सिद्धिः शब्दस्य पुल्लिंग प्रथमा बहुवचनमस्ति। हाँ, सिद्धि पुल्लिंग वा? नास्ति वा महोदय? सिद्धि पुल्लिंग शब्द वा? सिद्धिः, सिद्धि, सिद्धयः। हाँ, सिद्धि सिद्धि सिद्धयः भवति, परन्तु पुल्लिंग शब्द न। स्त्रीलिंग है ना? स्त्रीलिंग शब्द। स्त्रीलिंग वा? मति शब्दवत्। मति शब्दवत्। मतिः, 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 मतयः। मतयः। सिद्धिः सिद्धिः सिद्धयः। सिद्धिः, सिद्धिः सिद्धिः सिद्धयः। अत्र सिद्ध इति धातोः क्तिन् प्रत्ययः भवति। सिद्धि, बुद्धि, मति, गति एते सर्वेषां शब्दानां क्तिन् प्रत्ययः भवति। यस्मिन् क्तिन् प्रत्ययः भवति ते सर्वे शब्दाः स्त्रीलिङ्गिकाः भवन्ति। गति, बुद्धि, सिद्धि, मुक्ति, बुद्धि, सिद्धि, मुक्ति, गति, मुक्ति, संविधातुम, संविधातुम। सुंदरेश महोदय, भवान वक्तुम् इच्छति वा? संविधातुम। अन्य कोऽपि? तुमुन् प्रत्यय सम अधिकं वि अधिकं धा धातु। उत्तमम्। सम उपसर्गेण सह पुनः वि उपसर्गेण सह धा इति लुधाय धारणपोषणयोः धातोः तुमुन् प्रत्ययः भवति। लुधाय धारणपोषणयोः। सो ओरिजिनल dhatu is ludhai, which is in upadesh avasthayam. So ludhai is the original dhatu. After the it sangya, only dha stays, and du and nya is getting deleted. So the meaning stands dharana poshanayoho vidhata vi upsargena sah dha dhatoho trich pratyaya vidhatru shabda. समान रीत्या ये धारणम यह धारणम पोषणम करोति सह धा इति तस्मिन् अर्थे भवति। दुरापे दुःखेन आप्यते यह सह तस्मिन्, which can be get up only with difficulties. So this type of work, in that sort of work, so in tasmin. So दुरापे दुर अधिकम आप इति धातो आप्लुरुं व्याप्तौ इति धातोः कश्चित् खल प्रत्ययः भवति. So this is not required at this stage. त्रिलिंग शब्द अत्र पुल्लिंग शब्द भवति सप्तमी विभक्ति एकवचनम. So when I say दुरापे, when I say त्रिलिंग शब्द, so apart from युष्मद् and अस्मद्, when त्रिलिंग शब्द when it comes, it has to mean as a विशेषणम. पुल्लिंग अपि भवति, त्रिलिंग अपि भवति, नपुंसकलिंग अपि भवति. त्वदधीनाः, तव अधीनाः, तत्र युष्मत् शब्दस्य त्वत् आदेशः भवति. त्वत् आदेशः भवति. अनन्तरं तकारस्य दकारः आदेशः. जस्ट् संधि भवति अत्र. When we are doing a samasa samastapadam, mat mama shabda or asmat shabda will get mat adesha, and yushmat shabda will get twat adesha. So it means also depending on the context, it can be anything from 2nd to 7th.
विभक्ति। अस्तु, एतस्मिन् कोऽपि सन्देहः अस्ति वा? Mother, how do you pronounce that muchlu, that muchye? And the second question was, is it ubhaypadi or is it just atmanepadi? Because no. This is when we are doing what do you say, karmani. It will always have a atmanepadi pratyaya. Okay. So even if it is a munchati, it is the original like munchati, but when we are doing a karmani, it will have a atmanepadi. Atmanepadi pratyaya. And how do you pronounce that? Muchlu. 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 Okay. Thank you. So this ra is not a lakara. It is ra. It is a swara. E, u, re, and r, which is a swara, and not a lakara. So you have to keep this in mind. It is a rakara. It's in swara. So you know there are 9 swaras. So in that, one of the swaras is r. And here, if you can just see, it is a Chandra Bindu, Anunasika Rakara asti. So tasya it sangya bhavati. Anunasika acha swarasya it sangya bhavati. So ap iti tishtati. अस्तु, अस्मिन् श्लोके कोऽपि सन्देहः अस्ति वा? एकवारं अहं वदामि। महोदय, तिन् प्रत्ययम् एकवारं वदतु महोदय। तिन् सिद्धयः सिद्ध इति धातु अस्ति, तस्मात् कृतिन् प्रत्ययः विधीयते। अनेन स्त्रीलिङ्ग शब्दः भवति। यथा बुद् धातोः कृतिन् प्रत्ययः भवति चेत् बुद्धि भवति, मति भवति, गति भवति। गम धातोः कृतिन् प्रत्ययः गति भवति। तादृशं यत्र यत्र कृतिन् प्रत्ययः युज्यते तत्र तत्र स्त्रीरूप शब्दाः भवन्ति। धन्यवादः। So it is basically, what is a gati or buddhi? It is a bhava, right? One is say you are doing a gamana kriya, and this is a bhava also, gati, buddhi. So this is a dhatu from which krudanta krut pratyaya is attached to make a new shabda which having all sort of vibhaktis. Now, सप्ततिः श्लोकं पश्यामः। दिलीपस्य प्रश्नं श्रुत्वा वसिष्ठः तदुपरि विचारं करोति। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदः। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदः। ये अस्माकं ये कोविड स्तरे पठितवन्तः, सुप्तमीन इति समासः तत्र सर्वत्र आगच्छति। मह्यं अयं श्लोकः बहु रोचते। पर्टिक्युलर्ली अयं शब्दः सुप्तमीन। इता दिलीपेन उक्तं स्वस्य दुःखं कारणं किम् इति उक्तं। केन कारणेन सः दुःखितः अस्ति इति एतावत् पर्यन्तं यत् उक्तं दिलीपेन, तदनन्तरं ऋषिः ध्यानमग्नः अभवत्। अस्माकं यदा वयं ध्यानं कुर्मः तस्मिन् समये अस्माकं कनिनिका प्यूपिल्स् इतस्ततः गच्छति। इट इज नॉट स्टेबिलाइज्ड, इतस्ततः भ्रमति। बट दोस् हू आर ऋषयः, सिद्धपुरुषाः ये सन्ति, ते समाधि अवस्थायां गत्वा तेषां कनिनिकाम् अपि निश्चले कर्तुं शक्नुवन्ति। So even they
can fix the pupils, and by pupils here also mean all that thought process which comes inside our mind when we are sitting in the dhyana, particularly in that particular time, all sort of thoughts come inside our mind. But what a beautiful upama Kalidasa has given here. Suptamina iva hradaha. Hradaha ityukte saraha sarovaraha. Idanim pashyantu sarasi tarangaha na santi. Uparitaha shantah sarovara vidyate. Parantu tasmin sarasi मीनाः सन्ति, जलचराः सन्ति, ते इतस्ततः गतिः कुर्वन्ति खलु. परन्तु यस्मिन् सरसि सुप्तमीनः अपि सुप्ताः भवेयुः, ते अपि स्वपन्ति. तस्मिन् सरसि कीदृशी शान्तिः भवति, तादृशी शान्तिः ऋषिः वसिष्ठः अपि मनसि निधाय तस्य ध्यानम् अकरोति, समाधि अवस्थायां प्राप्नोति सः. अनन्तरं सः क्षणमात्रमेव स ध्यानं करोति. तस्याम् अवस्थायां गत्वा सः तस्य कारणं ज्ञातुं प्रयतते ऋषि. अस्माकं ऋषयः सर्व त्रिकालज्ञानिनः सन्ति, त्रिकालदर्शयः सन्ति. भूतकाले किम् अभवत्, भविष्यकाले किं भविष्यति, अस्मिन् काले किं भवति, सर्वेषां ज्ञानं ते सम्यक् रीत्या ज्ञातुं शक्नुवन्ति. अतः यथा दिलीपेन उक्तं यत् उक्तं तत् श्रुत्वा वसिष्ठः ध्यानभग्नः अभवत्. क्षणमात्रम् एव ते लोचने स्तिमिलिते इत्युक्ते निश्चलं कृतं. कीदृशः भवति इदानीं सुप्तमीन इव ह्रदः. यस्मिन् सरसि मीनाः अपि सुप्ताः भवन्ति, मीनाः अपि शयनं कुर्वन्ति तस्मिन्. तादृशी हृदि अथवा सरसि यस्मिन् शान्तिः भवति, तादृश्याम् अवस्थायां वसिष्ठः अपि गच्छति. इदानीं तत्र गत्वा तत्र कारणम् अपि ज्ञातुं शक्नोति. वयम् अग्रिमे श्लोके पश्यामः. इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव ह्रदः. इदानीं पदच्छेदः कः करोति वा? कृष्णप्रिया भगिनी करोति वा? अहं करोमि. सत्यमूर्ति विजया भगिनी, अस्तु. ये कर्तुम् इच्छति कृपया वीडियो उद्घाटयतु. अहं न द्रष्टुं शक्नोमि, अनेन आह्वयितुं न शक्नोमि. अस्तु, स्वागतं भगिनी, वदतु. इति विज्ञापितः राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिः तस्थौ सुप्तमीनः सुप्तमीनः इव हृदः. उत्तमम्. एतस्मिन् श्लोके सन्धयः वदति वा? विज्ञापितः राज्ञा विसर्गस्य उत्वम् and gunam. उत्तमम्. And क्षणमात्रम् अनुस्वारसन्धि. अत्र अनुस्वारसन्धि न विद्यते खलु, केवल संयोगः अस्ति. क्षणमात्रं ऋषि. ओके. पदविगमनं न कुर्मः वा? क्षणमात्रम् इति वक्तुं शक्नुमः. क्षणमात्रम् अधिकं ऋषिः. अत्र मकार हलन्त अस्ति. यदा तस्मात् अनन्तरं कोऽपि स्वरः आगच्छति,
व्यञ्जन आगच्छति तर्हि सन्धि न भवति, केवलं ओके संयोगः। ओके वदतु इदानीं। ऋषिः अधिकं तस्थौ। Sorry, I am not hearing. ऋषिः अधिकम्, अन्य सर्वे वक्तुं श्रोतुं शक्नुवन्ति खलु? अहं वदामि वा? आं महोदय। आं महोदय। सत्यामूर्ति अहं भगिनी वदामि वा? वदति। सत्यामूर्ति भगिनी श्रोतुं शक्नोति वा? आम् आम् हा, तर्हि क्षणमात्रं ऋषि जातम्, इदानीं ऋषिः अधिकं तस्थौ। ऋषिस्तस्थौ विसर्गस्य सकारादेशः। उत्तमम्। अनन्तरं सुप्त मीन इव विसर्गस्य लोपः। उत्तमं। केन कारणेन लोपः भवति? विसर्गस्य अनन्तरम् अकार ह्रस्व इकार स्वरः अस्ति, अतः ह्रस्व अकार विहाय कोऽपि स्वरः भवति, तर्हि विसर्गस्य लोपः भवति। उत्तमं। तत्र पश्यन्तु, विज्ञापितः अधिकं राज्ञा, विसर्गस्य उत्वम् अधिकं गुणादेशः, गुणसन्धिः भवति। ऋषिः अधिकं तस्थौ, विसर्गस्य सकारादेशः। सुप्तमीनः अधिकम् इव, विसर्गस्य लोपः। सामान्यार्थं पश्यामः। दिलीपस्य प्रार्थनानन्तरम् असन्ततेः कारणं ज्ञातुं वसिष्ठः एकक्षणं नेत्रे निश्चलीकृत्य स्थितवान्। यथा सरोवरे मीनः सुप्तः चेत् सरोवरः क्षणमात्रं निश्चलः भवति, तथा तादृशमेव स्वस्य नेत्रे अपि स्तिमिलिते कृतवान्। So he fixated the pupils or whatever say, and he closed the eyes and went into the dhyana avastha for kshanamatramev, for some seconds only, and to find out the reason of the king being without any heir or santati. गुरोः वसिष्ठस्य समीपे राजा दिलीपः एतावत् पर्यन्तं सन्ततेः अभावस्य विषये प्रार्थनां कृतवान्। दिलीपस्य मनोवृत्तां श्रुत्वा मुनिवर्यः तस्य पुत्रप्रतिबन्धकारणं ज्ञातुं किञ्चित् कालं ध्यानस्थः अभवत्। विशालसरोवरे जलचराः निद्रिताः गतिविहीनाः चेत् सरः निश्चलः च भवति। तथैव क्षणकालं यावत् समाधिस्थः वसिष्ठमुनिः निश्चलनयनः सञ्जातः। So here not only our pupils but our thought process while we are doing in a samadhi or dhyanam or meditation, we have to control everything. So as and we have that abhyasa of doing the meditation dhyana, gradually we will be able to control our thoughts and along with it our pupils and everything. That is why it is said that to focus your pupils in front of your nose, at least, so you can focus on something. Gradually it will be automatic. You don't need to focus on anywhere. अवगन्तुं शक्नुवन्ति वा सर्वे? श्लोकाः सरलाः एव सन्ति। महोदय। Thus respectfully informed by the king, Vignapitaha, the saint remained for a moment with his eyes fixed in a meditation, like a tank with its fish asleep. अन्वयार्थः इति इत्युक्ते एवं राज्ञा महाराजेन दिलीपेन। अत्र अमरकोशे सिनोनिम्स् अपि दत्तानि सन्ति। चक्रवर्ती, सार्वभौमः इति अमरकोशे दीयते। चक्रवर्तिन् इति प्रातिपदिकं। विज्ञापितः, निवेदितः, मुनिः वसिष्ठ महर्षिः। सुप्तमीनः, निद्रिताः
मत्स्याः यस्मिन् तादृशः ह्रदः। इदानीं मत्स्याः मीनाः एतस्यापि अमरकोशे भिन्नानि शब्दानि दीयन्ते। मीनः इत्युक्ते पृथुरोमा, झषः, मत्स्यः, वैसारिणः, अण्डजः, विसारः, शकुली, एतानि नामानि सन्ति। All synonyms given in Amarkosha for fish. ह्रदः, सरः, सरोवरः इत्यस्यापि बहु अमरकोशे दीयते। जलाशयः, जलाधारः, तत्र अगाध जल अस्ति। अगाध अनफेथमेबल और डीप, अगाध जल ह्रदः। इव इत्युक्ते यथा, क्षणमात्रं क्षणमेव, ध्यानस्तिमितलोचनः, यस्य नयने ध्यानेन निश्चले स्तः। So because there are two nayanas, is always द्विवचनं प्रयुक्तम् अत्र। नयनम् इति नपुंसकलिङ्गे भवति। अनेन फलं फले फलानि इत्यनेन नयने इति पदस्य प्रयोगः। ध्यानेने निश्चले स्तः। स्तिमितम् इत्युक्ते निष्कम्पम् अचञ्चलम्। पुनः लोचनं, नयनं, नेत्रम्, ईक्षणं, चक्षुः, अक्षिणी, दृक्दृष्टिः इति अमरकोशे समानानि नामानि दीयन्ते। तस्थौ स्थितवान्। स्था ष्ठा इति गतिनिवृत्तौ इति धातोः लिट् लकार प्रथम पुरुष एकवचनं। तस्थौ। अस्मिन् कोऽपि सन्देहः अस्ति वा? नास्ति चेत् अग्रे सरामः। इदानीं वाक्यविश्लेषणं कुर्मः। तस्थौ इति क्रियापदं प्रथमा विभक्तौ विज्ञापितः ऋषिः ध्यानस्तिमितलोचनः सन् इति पदम् अस्माभिः अध्याह्रियते। ह्रदः सुप्तमीनः इति प्रथमा विभक्तौ सन्ति। तृतीया राज्ञा अव्ययानि क्षणमात्रम् इति इव। तत्र पश्यन्तु, आकाङ्क्षाक्रमेण वयं पश्यामः अन्वयः कथं भवति। तत्र पश्यतु, इति राज्ञा विज्ञापितः ऋषिः ध्यानस्तिमितलोचनः सन् सुप्तमीन ह्रदः इव क्षणमात्रं तस्थौ। So first you have to see iti, then accordingly यथा राज्ञा विज्ञापितः ऋषिः ध्यानस्तिमितलोचनः सन्। सन् means in the state of being. सन् सुप्तमीनः ह्रदः इव क्षणमात्रं तस्थौ. For some time only he just controlled his senses and went into the samadhi or dhyana. कथम अन्वयः भवति इति आकाङ्क्षाक्रमः पश्यतु। तस्थौ इति क्रियापदं कः तस्थौ? ऋषिः ऋषिः वसिष्ठः। कीदृशः ऋषिः? विज्ञापितः। विज्ञापितः ऋषिः। केन विज्ञापितः? राज्ञा विज्ञापितः। राजन् इति शब्दस्य तृतीया विभक्ति राज्ञा। किमिति विज्ञापितः? यत् पूर्वस्मिन् श्लोके यत् उक्तम् इति। कथं भूतः तस्थौ? ध्यानस्तिमितलोचनः। सो ध्यानस्तिमितलोचनः सन् तस्थौ इति। किमिव तस्थौ? ह्रदः इव। कीदृशः ह्रदः? सुप्तमीनः। कियन्तं कालं यावत् तस्थौ? क्षणमात्रम्। कियन्तं कालं यावत् तस्थौ? क्षणमात्रम् एव। अत्र पश्यन्तु, पुनः एकवार वदामि। तस्थौ इति क्रियापदं कः तस्थौ? ऋषिः तस्थौ। कीदृशः ऋषिः? विज्ञापितः। केन विज्ञापितः? राज्ञा। किमिति विज्ञापितः? यत् पूर्वस्मिन् श्लोके उक्तं तत् इति। कथं भूतः तस्थौ? ध्यानस्तिमितलोचनः सन् तस्थौ। किमिव
तस्थौ इदानीम् उपमा क्रियते ह्रदः इव कीदृशः ह्रदः सुप्तमीनः कियन्तं कालं यावत् तस्थौ क्षणमात्रम् तर्हि अन्वयः कथं भवति इति राज्ञा विज्ञापितः ऋषिः ध्यानस्तिमितलोचनः सन् सुप्तमीनः ह्रदः इव क्षणमात्रं तस्थौ। अवगन्तुं शक्नुवन्ति वा महोदय? क्षणमात्र के लिए हम लोग कथम कालम उपयोज्य कियत जब हम लोग को पूछना होता है क्वेश्चन कियत कालम हम लोग बोलेंगे और तो हमेशा वो अब कियत शब्द है उसको जब हम लोग नपुंसक लिंग में आएगा दूसरी विभक्ति है सेकंड द्वितीय विभक्ति कियंतम कालम कियंतम कालम यावत तस्थौ क्षणमात्रम काल के लिए ऐसा कितने काल के लिए वो ठहरा हाँ क्षणमात्रम तम तस्थौ कियंतम कालम। धन्यवादः। कियत् इति प्रातिपदिकं कियत् कियता कियत् इति रूपं भवति व्याकरणंशः समासश्च पश्यामः इति अव्ययं भवति एवं वृत्तान्तम् एतावत् पर्यन्तं यत् जातम् इति विज्ञापितः वि इति उपसर्गेण सह ज्ञा धातोः निच् प्रत्ययः तथा कृत प्रत्ययः यदा ये निच् प्रत्ययः विषये पठितवन्तः ये जानन्ति यत् आकारान्त धातुभ्यः उगागं भवति यदा ज्ञापितवान् इति भवति तादृशं वि उपसर्गेण सह ज्ञा धातोः निच् प्रत्ययः तथा कृत प्रत्ययः भवति तस्मात् तस्मिन् पुगागम भवति तर्हि अकारान्त पुल्लिंग प्रथमा एकवचनं विज्ञापितः ऋषेः इति विषये विशेषणमस्ति कीदृशः ऋषिः विज्ञापितः ऋषिः राज्ञा नकारान्तः राजन् शब्दः पुल्लिंग तृतीया एकवचनं राजन् शब्दस्य राज्ञा ऋषिः इकारान्त पुल्लिंग प्रथमा एकवचनं ध्यानस्तिमितलोचनः इति समस्तपदमस्ति अत्र तस्य विशेष विग्रहवाक्यं कथं भवति ध्यानस्तिमिते ध्यानेन स्तिमिते ध्यानेन स्तिमिते तृतीया तत्पुरुष समास so stimitam is to remain fixed so what is the reason of being fixed because of the dhyanam so karanam asti dhyanam so karanam atra karanam asti dhyanam anena tritiya tatpurusha samasah ध्याने एक टंकण दोष अस्ति ध्यानस्तिमितलोचनः ध्यानस्तिमिते लोचने यस्य सः ध्यानस्तिमितलोचनः ध्यानस्तिमिते लोचने यस्य सः सो सस्य द्विवचनान्त शब्दः नपुंसकलिंग शब्दः सो फल रूपं भवति फलवत् भवति तर्हि ध्यानस्तिमिते लोचने यस्य सः बहुव्रीहि समास अकारान्त पुल्लिंग प्रथमा एकवचनं पुनः ह्रदः अकारान्त पुल्लिंग प्रथमा एकवचनम् अगाध जलाशयः so to which we cannot fathom the depth which is agadha इव अव्ययम् क्षणमात्रम् इतदपि अव्ययम् तस्थौ स्था इत्युक्ते ष्ठा इति धातुः ओरिजिनल उपदेश रूपम् अस्ति ष्ठा तति षकारस्य सकारादेशः भवति ये धातवः षकारादि भवति तस्य सकारादेश दन्तसकारादेश भवति इति सत्वादि कार्याणि इति उच्यते यथा वयं इति संज्ञा कुर्मः
इत्संज्ञा समाप्य वयं सत्वादिकार्याणि कुर्मः to get the particular root of the dhatu we want to use. But this is not applicable for all the shakara antu, only for some dhatu. We have the exceptions like shtiv dhatu, to spit, shtiva. So it remains as a shtiva. So stha, ष्ठा गति निवृत्तौ इति धातोः लिट् लकार प्रथम पुरुष एकवचन। अत्र अलङ्कार अपि उपमा अलङ्कार दीयस्ते पूर्णोपमा यदि वयं वक्तुं शक्नुमः। हृदये मीनानां शयनेन निश्चलम् इव मुनौ वृत्तीनां निरोधेन समाधिस्थितिः वर्णति। उपमेय हृदः उपमानं सुप्तमीनः उपमान द्योतकः इव साधारण धर्म निश्चलता। So he has been compared with suptamina hradaha, and it is a purnopama alankara, well, or for ghatak dravyani, or we can see if we miss either of them, so it's become luptopama. महोदय, very nice. वदतु महोदय। अत्र हृदय इत्युक्ते मनः अहं चिन्तयामि। न हृदः इत्युक्ते सरोवरः। आम् धन्यवादः। हृदि न। आम् धन्यवादः। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदः। कोऽपि वक्तुमिच्छति चेत् अहं वदामि। हाँ वदतु विजया भगिनी। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदः। उत्तमम्। अहं वदामि वा? हाँ वदतु कामेश्वरी। इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदः। उत्तमम्। अन्य कोऽपि वक्तुमिच्छति वा? महोदय, मया शङ्का अस्ति। हाँ वदतु। इधर जो कंपैरिजन किया गया है वो जो जल में जो मीन है वो ये ऋषि के साथ नहीं जल में हम लोग क्या बोलते हैं, जैसे आप एक इमेजिन करिए कि कोई एक सरोवर है, कोई भी एक जलाशय है, बड़ा पॉन्ड, उसमें तरंग नहीं होते। तरंग नहीं होने से कैसा ऊपर से शांत रहता है। सपोज करो आप वायु नहीं है, तो वायु नहीं है तो तरंग भी नहीं उसमें उत्पन्न नहीं होता, एकदम शांत, जैसे लगता है कि ऊपर बर्फ से ढका हुआ स्थिर है। लेकिन उसके अंदर में जलचर हैं, वो अंदर में यहाँ से वहां भटकते रहते हैं। तो हम लोग सोचिए, अब जी हम ध्यान अवस्था में बैठे हैं तो हम लोग बाहर से तो शांत लगते हैं, लेकिन हमारा माइंड घूमते रहता है अंदर में। तो यहाँ पर वो भी बोला गया है कि वो कैसा ध्यान था उनका, कि जहाँ ऐसा सरोवर जैसे इसमें मीना ज्योति अंदर में जलचर भी है, जो अंदर में फिशेस भी है, वो भी कुछ हलन चलन नहीं कर रही, वो भी सुप्त मीना, वो भी शयन करती हैं। तो वो टाइप का सरोवर कैसा शांत होगा, वो शांति की पराकाष्ठा जिसको बोलते हैं, वो पराकाष्ठा ध्यान में उसमें लगाई, समाधि अवस्था में गए क्षण मात्र के लिए। सो उपमा अलंकार जो अलंकार है वो जलाधर और मीन के साथ किया हुआ है। हाँ, जैसे वो यहाँ पर मुझे डाउट है महोदय कि
उपमालङ्कारः अहं जानामि तत्र उपमेयः उपमानं अलङ्कार हृदः और सुप्तमी चतुर्कारणं होता है। कैसा वहां पर मुझे डाउट था। हाँ, हृदः जैसे सरोवर है, सरोवर हाँ। आप ऋषि के साथ में आप ले लीजिए। उपमान सुप्तमीनः, सुप्तमीनः आप विचार भी ले सकते हैं, और जो मैंने जो आगे सब चाहे प्यूपिल्स, आंख की प्यूपिल्स जो घूमती रहती है वो आप ले सकते हैं। और इव वो उपमान जो उपमान द्योतक शब्द है, वो साधारण धर्म, वो निश्चलता है। वो आप मन के विचारों को भी कंट्रोल करके आप निश्चल कर सकते हैं, और जब आप फोकस करेंगे तो आपकी जो प्यूपिल्स हैं वो भी स्थिर हो जाएंगी, आपके विचार आने बंद हो जाएंगे। धन्यवादः। अस्तु, अग्रे सरामः। आम्, समयः अस्ति, वयं कर्तुं शक्नुमः। इदानीं सः वसिष्ठः किं दृष्टवान् इति सः राज्ञे विज्ञापयति। इदानीं ध्यानेन पुत्रप्रतिबन्धकारणं विज्ञाय वसिष्ठः दिलीपं वदति। सः ज्ञातवान् वसिष्ठः केन कारणेन। इदानीं कोऽपि मा लिखतु, पदच्छेदः अहं पृच्छामि। अस्तु, ध्यानेन पुत्रप्रतिबन्धकारणात् कारणं विज्ञाय वसिष्ठः दिलीपं वदति। सः दिलीपं किं वदति? सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्। सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्। सः अपश्यत्, सः वसिष्ठः अपश्यत्, प्रणिधानेन ध्यानेन समाधि अवस्थायां समाधिना अपश्यत्। सः किं अपश्यत्? सन्ततेः स्तम्भकारणात्, केन कारणेन सन्ततिः न भवति, तस्य स्तम्भनं भवति इति सः कारणं द्रष्टुं शक्नोति। इदानीं भावितात्मा यस्य अंतरात्मा शुद्ध भवति, शुद्धात्मा। भुवः भर्तुः, भुवः भू इत्युक्ते पृथ्वी, भुवः भर्तुः पृथ्वीपतेः, पृथ्वीपतेः स्तन्ततेः स्तम्भकारणं सः द्रष्टुं शक्नोति। अथ आफ्टर seeing, after getting the knowledge of the reason why he is not having any son, he enam pratyabodhayat. Enam ityukte Dilipam pratyabodhayat. Again he said to Dilipam. So sopashyat pranidhanena santate stambhakaranam भावितात्मा भुवो भर्तुर अथैनं प्रत्यबोधयत्। भुवोः, भूः इत्युक्ते रूपम् अस्ति, भू इत्युक्ते भूः इत्युक्ते पृथ्वी। भुवः षष्ठी विभक्ति, भुवः भर्तुः, भर्तुः यः धारण पोषणं करोति, पालयति, भर्तुः भर्ता। सो पृथ्वीपति, पृथ्वीपतेः स्तन्ततेः स्तम्भकारणं सः प्रणिधानेन ज्ञातुं शक्नोति। इदानीं वसिष्ठः, आफ्टर गेटिंग दैट पर्टिकुलर नॉलेज, अथ एनम इत्युक्ते दिलीपं प्रत्यबोधयत्, पुनः वदति, दिलीपं कथयति। इदानीं so these shlokas are very easy to understand. So if you have any difficulty, just let me know. So pashyat pranidhanena samadhina dhyanena संतते स्तंभकारणं भावितात्मा भुवो भर्तुरथेनं प्रत्यबोधयत्। पारायणम् इदानीं कुर्मः वा? कृष्णप्रिया भगिनी आरम्भं। एकः शङ्का। वदतु। आम्, तत्र भावितात्मा भुवो भर्तुः वक्तुं शक्नुमः वा? यति यथा इच्छति चेत् यति स्वीकर्तुं शक्नोति। अष्टः, यदा अष्टः वर्णः समाप्तः भवति तस्मिन् समये तत्र स्वीकर्तुं शक्नोति। सन्धिविच्छेदः अपि भवति। भर्तुः इति वक्तव्यं भवति तस्मिन् समये।
भावितात्मा भुवो भर्तुः अथेनं प्रत्यबोधयत्. When we are doing a yati, you have to complete the padam also. We can say bhartur and rathenam. It will be a different context also. So, Krishna Priya Bhagini, Arambam Karutu. सोपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवो भर्तुर्रथैनं प्रत्यबोधयत्. पुनः अत्र विसर्गस्य सकारादेशः भवति चेत् कथम् उच्चारणं भवेत्? सन्तते स्तम्भकारणम्. एकवारं पुनः वदतु. आम् महोदय. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुर्रथैनं प्रत्यबोधयत्. उत्तमम्, उत्तमम्. उपलरी भगिनी वदतु. आं महोदय, नमस्कारः. नमस्कारः. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. उत्तमम्. सत्यासी भगिनी. आं महोदय. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. भवती गीतायाः पारायणं कुर्वन्ती अस्ति खलु वारं वारम् इति तस्य अभ्यासः भवति, तादृशमेव वदति अत्रापि. समानरागमेव भवति. अनुष्टुप् छन्दसि समानरागमेव भवितुम् अर्हति अत्र. परन्तु यथा सा वदति, यदा गीतायाः पारायणं भवति तस्मिन् समये यदा वयं वदामः तादृशमेव सा वदति. अतः मया अपि ऊहां कृता इति. इदानीं का वदति सत्यामूर्ति भगिनी? अहं वदामि वा? हाँ, एकमेकं कृत्वा. अहं वदामि. हाँ, विजया भगिनी वदतु. सोपश्यत् प्रणिधानेन सन्ततेस्तम्भकारणं भावितात्मा भुवो भर्तुरथैन प्रत्यबोधयत्. अथेनं प्रत्यबोधयत्. भर्तृरथैनं प्रत्यबोधयत्. अत्र अनुस्वारस्य मकार उच्चारणं भवति. अत्र पवर्ग अस्ति. अत्र पश्यतु, पवर्गस्य पञ्चम वर्ण मकार प फ ब भ म. पुनः वदतु. द्वितीया पंक्ति पुनः वदतु. भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. भर्तुरथैनं प्रत्यबोधयत्. उत्तमम्. अन्य कोऽपि वक्तुम् इच्छति वा? कौशतोष महोदय. अहं वदामि. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. उत्तमम्. कामेश्वरी भगिनी. नमस्कार. सोपश्यत् प्रणिधानेन सन्ततस्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. No, you cannot take a yati at atheinam. पुनः एकवारं वदतु. ध्यानेन शृण्वन्तु. भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्. उत्तमम्. भवानी महोदय. सोपश्यत् प्रणिधानेन सन्तते स्तम्भकारणं भावितात्मा भुवो भर्तुः अथैनं प्रत्यबोधयत्. उत्तमम्.
कोऽपि अन्य वक्तुम् इच्छति वा? अन्य कोऽपि? कामिनी भगिनी वक्तुम् इच्छसि वा? सोपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवो भर्तुः अथैनं प्रत्यबोधयत्। गुरोः वसिष्ठस्य समीपे राजा दिलीपः एतावत् पर्यन्तं सन्ततेः अभावस्य विषये प्रार्थनां कृतवान्। सम्प्रति गुरुवसिष्ठः तत् कारणं ज्ञातुं किञ्चित् कालं यावत् नेत्रे स्थिरीकृत्य अवलोकितवान्। यथा सरसी मीनाः सुप्ता तिष्ठन्ति तादृशमेव सः ध्याने अभवत्, समाधि अवस्थायां गत्वा अभवत्। अत्र भावितात्मा शुद्धचित्तः महर्षि वसिष्ठः ध्यानेन किञ्चित् कालाम् अवलोकितवान्। So he tried to view the reason, to find out the reason. संतानस्य अवरोधस्य कारणं किम् इति पुनः दिलीपाय कथितवान् अपि। So the meaning is very simple. सोपश्यत् प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवो भर्तुः अथेनं प्रत्यबोधयत्. So first he sat in the samadhi avastha, then when he found out the reason of bhuvoh bhartuh dilipasya santatehe stambhakaranam, then he enam pratyabodhayat. So again he told the king. Enam द्वितीया विभक्ति. इदानीं कृष्णप्रिया भगिनी संधि विषये. महोदय कृष्णप्रिया भगिनी, कृष्णप्रिया. सः अपश्यत् सोपश्यत् विसर्गस्य उत्वं देन् अहं विस्मृतवती. तेन कारणेन वारं वारं मया पृच्छ्यते खलु. आं महोदय, धन्यवादः. मम रगेषु कोऽपि न विस्मरेत्. आं महोदय. सः अधिकं अपश्यत् विसर्गस्य उत्वम् अनन्तरं. Now just imagine this. We have a visargasya utvam, so it will be an ukara. Here we have a sa and u. What it can be? What other sandhi can it happen? Akara asti anantaram ukara asti. ukara guna sandhi. Ha, tari okara bhavati. okara bhavati. पुनः एकः सन्धि अस्ति अत्र. वो जो पूर्वरूप संधि. पूर्वरूप संधि. सो पश्यत् प्रणिधानेन इदानीं प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवः भर्तुः. तत्र विसर्गस्य उत्वं गुणादेशः. भर्तुः अधिकं अथ तत्र अपि विसर्गस्य रेफः अस्ति. विसर्गस्य रेफादेशः. अधिकं श्रूयते वा? आं महोदय. कदाचित् अन्तर्जालसमस्या अवर्तत. अन्य कोऽपि प्रयत्नं करोतु. कामेश्वरी भगिनी वदतु इदानीं. कामेश्वरी भगिनी वदामि वा? हा, वदतु. भर्तुः अतः भर्तुरत विसर्गरेफसन्धि अत प्लस् एनम् अतैनं
वृद्धि संधि प्रति अबोधयत् प्रति प्लस अबोधयत् यणु संधि प्रत्यबोधयत्। उत्तम उत्तम। सः अधिकम् अपश्यत्। समाप्तम् समाप्तम्। सः अधिकम् अपश्यत् विसर्गस्य उकारादेशः अधिकं गुणादेशः अधिकं पूर्वरूपसन्धिः। So when this three happens, when there is a visarga, before that there is an harasvakarha, after that there is also harasvakarha. So saha and apashyat. So there are both harasvakara. And one more time it happens is when there is an ekara before the visarga, and after that there is a harasvakara. So Purvarup happens there only. Saha adhikam apashyat visargasya ukaradeshah gunadeshah Purvarup sandhi. Bhuvah bhartuhu visargasya ukaradeshah adhikam gunadeshah. So here it is, the Purvarup is not happening because here there is no Hasvakara, just a ukaradesha. So had it been abhartuhu, for example, it can happen apurvarup sandhi api. Bhartuhu adhikam atha visargasya refadeshah atha adhikam enam vruddhi sandhihi prati adhikam abodhayat yan sandhihi. Clear? Sandhi vishaya shanka nasti khalo? अंतर्ज्ञानी वसिष्ठः समाधिना दिलीपस्य संततेः अभावस्य कारणं ज्ञातवान् तथा च दिलीपं कथितवान्। शुद्धान्तकरणः शुद्धचित्तः वसिष्ठ ऋषिः ध्यानावस्थायां दिलीपस्य संतानविहीनतायाः कारणं ज्ञात्वा महाराजं प्रति एवम् अवदत्। So now it is just saying that he knew the reason and he is speaking to the Dilipa. What he is speaking to Dilipa will come in the next shloka. Next shloka onwards. So he whose soul was purified by ascetic exercises like Bhavitatma, discovered by meditation the cause of the stoppage of issue to the Lord of the earth, Bhuvoh Bhartuhu, Bhuvah Bhartu, Bhuvo Bhartuhu, Drupatihi, Bhumipatihi, and then informed him thus. What is informed him will come in the next shloka. Anvayartham Rishyamaha, Saha Vasishtaha, Pranidhanena, Pranidhanena, Dhyanena, Chitta Ekagrena, Bhavitatma Shuddhanta Karanaha Pavitra Hradayah Bhuvaha Prithivyaha Bhu iti Shabdaha Bhavati Tasya Shashti Vibhakti Bhuvaha Strilinga Shabda Etani Padani Amarkoshe Dattani Santi Bhu Bhumihi Achala Ananta Rasa Vishvambhara Sthira Dhara Dharitri Dharanihi Shroni Jya Kashyapi Kshitihi Sarvasaha Vasumati Vasudha Urvi Vasundhara Gotra Kuhu Prithivi Prithvi Lakshma Avanihi Medini Mahi Vipula Kahvari Dhatri Gaurila Kumbhini Kshama Jagati Ratnagarbha Bhutadhatri Abdhi Mekhala Etani Padani Amarkoshe Diyante. Mikoswa నేను వెళ్తాను. इतोपि अधिकम् अस्ति रत्नसुः रत्नगर्भा एतानि अस्ति. So each and every word which is given in the Sanskrit Sahitya or Sanskritam Vangmayam, just not for the sake of identifying a particular object. Each has a different meaning. For example, we said Vasundhara. Vasundharati iti Vasundhara. Suppose he tries
having that vasuh iti vasum dharati. Ratnadhara, Ratnagarbha, Ratnani suyate, Saha Ratnagarbha. So she who gives the birth to the Ratnani, Ratnagarbha. Ratnani suyate iti Ratnasuhu. So tadrishani padani santi. So each and every word has its own meaning. Just don't, for the sake of giving different names, it doesn't happen in Sanskritam. So bhartuhu, rakshakasya. So again there are Amar Kosha giving different dhava. Santatehe vamshabhivruddhehe apatyasya. Santatihi kotram kulam abhijanaha anvayaha vamshaha anvavayaha santanaha. एतानि पदानि सन्तति इति पदस्य दीयते. स्तंभ कारणम प्रतिबंध कारणम अवरोधस्य हेतुम. स्तंभौ स्थूणा जडी भावौ इति अमरकोशे दीयते. So if you want to learn synonyms and improve your vocabulary, just study Amarkosha. एतस्मिन् कोऽपि सन्देहः अस्ति वा? सरलानि पदानि एव सन्ति. अपश्यत् स्मरणं कर्तुम् अमरकोश कहाँ मिलेगा? ऑनलाइन मिलेगा. आप कोई भी बुक स्टोर में जाएंगे तो मिलेगा अमरकोश. अच्छा, ऑनलाइन भी मिल जाए. हाँ, उसके 2 वर्जन मिलेंगे. एक गुटका है छोटा, एक बड़ी किताब भी है उसकी, दोनों. छोटा और बड़ा. जो छोटा जैसे आशुतोष जी ने बोला वो सिर्फ संस्कृत में होगा, और ये जो बाकी वाला है वो पूरा विद अर्थ के साथ में दिया होगा शायद. अच्छा. अथ ततः परम अनंतरम एनम इमं दिलीपम प्रत्यबोधयत् जज्ञापयत् ज्ञापितवान् इति. वाक्य विश्लेषणम विभक्तिश्च पश्यामः. क्रियापदम अपश्यत् प्रत्यबोधयत्. So there are 2 kriyapadam. So there are 2 different anvayam. So khanda anvaya and padanvaya iti bhavati. Dandanvaya. So when there are different types of anvaya, one is taking the whole shloka, because there is only one kriyapadam, so we can take a whole shloka in one anvaya. And there are more than one kriyapadam in a shloka, so we can just split the shloka into different kriyas, and then we can do the anvaya accordingly. And here we are doing dandanvaya. Dandan ityukte, by bifurcating the shloka. So apashyat, pratyabodhayat. There are 2 kriyapadam. Prathama vibhaktau saha bhavitatmaha. द्वितीया स्तंभकारणम एनम. एक निमिष. द्वितीया तृतीया प्रणिधानेन षष्ठी संततेः भुवः भर्तुः. भर्तुः अव्ययानि अथ. So चित्रम प्रथमं चित्रम अपश्यत् इति क्रियापदम अस्माभिः स्वीकृतम्. अपश्यत्, कः अपश्यत्? सः. कीदृशः सः? भावितात्मा. सो वसिष्ठः अस्मिन् सन्दर्भे किम् अपश्यत्? स्तम्भकारणम्. कस्य स्तम्भकारणं? सन्ततेः. पुनः कस्य सन्ततेः? भर्तुः. पुनः कस्य भर्तुः? भुवः भर्तुः. एंड केन अपश्यत्? प्रणिधानेन, ध्यान समाधिना. सो सः भावितात्मा सः
भुवः भर्तुः सन्ततेः स्तम्भकारणं प्रणिधानेन अपश्यत् इति प्रथमस्य पङ्क्तेः अन्वयः। इदानीं अपश्यत् अस्माभिः दृष्टं। तृतीयं पङ्क्तौ प्रत्यबोधयत् अथ एनं प्रत्यबोधयत् तादृशमेव। Then he informed him. That's all. प्रत्यबोधयत् प्रति अधिकम् अबोधयत्। कः प्रत्यबोधयत्? सः ऋषिः वसिष्ठः। कं प्रत्यबोधयत्? एनम्। एनम् इत्युक्ते दिलीपं। कदा प्रत्यबोधयत्? अथ, when he knew the reason of his stoppage of santati. अथ एनं प्रत्यबोधयत्। संपूर्ण अन्वय कथं भवति? सः भावितात्मा भुवोः भर्तुः सन्ततेः स्तम्भकारणं प्रणिधानेन अपश्यत्। अथ एनं प्रत्यबोधयत्। First he got to know the reason of him not having the children, and then he informed Dilipa. व्याकरणंशः समासश्च पश्यामः। सः, इदानीं सः अस्ति। इदानीं वदतु, सः, भवानी महोदय, सः अस्य व्याकरणंशः वदतु। दकारान्त तत् शब्दः पुल्लिंग एकवचनं सः प्रथमा विभक्ति एकवचनं पुल्लिङ्गः। उत्तमम्। इदानीं सर्वे वीडियो किं कुर्वन्ति? वीडियो उद्घाटयतु, अहं कं वा पृच्छामि। केहुर् महोदय, इदानीम् अपश्यत्। अपश्यत् द्रश् धातु लंग लकार प्रथमा पुरुष एक वचन कर्तरी लंग लकार and परस्मैपदी रूपं। अपश्यत्। दृश् इति धातुः दृशीर् इति उपदेश अवस्थायां दृशीर् इति धातुः प्रेक्षणे इति अर्थः। धातुः लङ् लकारः प्रथम पुरुष एकवचनं। प्रणिधानेन कः वदति? सत्या भगिनी, सत्यासी भगिनी। महोदय, प्रणिधान अकारान्त प्रणिधान शब्दस्य प्रथमा अस्ति, पुल्लिङ्ग तृतीय एकवचनमस्ति। उत्तमम्। अकारान्तः नपुंसकलिङ्गशब्दः, प्रणिधान शब्दः तृतीया विभक्ति एकवचनं। प्रणिधीयते अनेन इति। प्र उपसर्ग नि उपसर्ग धा धातोः ल्युट् प्रत्ययः भवति। प्रणिधानम् इति। प्रणिधानम् इति प्रातिपदिकं, प्रणिधान इति प्रातिपदिकं भवति। यदा ल्युट् प्रत्ययः भवति चेत् सर्वदा नपुंसकलिङ्गमेव भवति। ल्युट् प्रत्ययान्तशब्दः। यदा अहं पठामि, अहं पाठस्य पठनं करोमि, सो पठनं विल् बि नपुंसकलिङ्ग शब्द। अहं गच्छामि, अहं गमनं करोमि, सो दिस् इस् अ ल्युट् प्रत्ययान्त शब्द। सन्ततेः कामिनी भगिनी वदति वा? सन्ततेः नास्ति इति मन्ये। भवानी महोदय प्रयत्नं करोति। सन्ततेः इकारान्त पुल्लिङ्गः शब्दः सन्ततिः चिन्तयामि पुल्लिङ्ग एव, द्वयोः वक्तुं शक्नुमः। सप्तमी विभक्ति। सप्तमी केन? न षष्ठी, क्षम्यतां, षष्ठी विभक्ति एकवचनं।
सन्ततिः इत्युक्ते इति स्त्रीलिङ्ग शब्द, स्त्रीलिङ्ग वा? तिन् अस्ति इकारान्त तिन् सन्तति शब्दः स्त्रीलिङ्ग शब्दः, षष्ठी विभक्ति एकवचनम्। एकवचनं, क्षम्यताम्। सम I उपसर्गेण thought सह both तन् लिङ्ग इति धातोः तिन् प्रत्यय, यदा मया पूर्वमुक्तं तिन् प्रत्ययः शब्दाः सर्वदा सर्वे स्त्रीलिङ्ग शब्दाः भवन्ति। आम्। सम उपसर्ग तन धातोः तिन् प्रत्ययः सन्ततिः। स्तम्भकारणम्, अत्र अहं वदामि, स्तम्भकारणं समासः अपि अस्ति अस्य। स्तम्भस्य कारणं षष्ठी तत्पुरुषसमासः, कारान्तः नपुंसकलिङ्ग द्वितीया एकवचनं। स्तम्भस्य कारणं भावितात्मा, भावितः आत्मा यस्य सः, भावितम् इत्युक्ते पवित्रं, भावितं पवित्रम्, आत्मा यस्य सः बहुव्रीहि समासः अयं। भावितात्मन् इति पुल्लिङ्ग शब्द भवति, एतस्य भावितात्मा प्रथमा विभक्तौ पुल्लिङ्ग एकवचनम्। भुवः उकारान्त भू शब्दः स्त्री षष्ठी विभक्ति एकवचनं। भू इति उकारान्त स्त्रीलिङ्ग शब्दः, तस्य षष्ठी विभक्ति भर्तुः। ऋकारान्त भर्तृशब्द षष्ठी विभक्ति एकवचनं। भर्तृशब्द ऋकारान्त तस्य षष्ठी विभक्ति एकवचनं भर्तुः इति भवति। अथ इति अव्ययम्। एनं, कोऽपि वदति वा? एनं, एनं शब्द लिंग विभक्ति वचनम्। इदम, इदम पुल्लिंग द्वितीय एकवचन। उत्तम। मकारांत इदम शब्द सर्वनाम शब्द पुल्लिंग द्वितीय एकवचनम्। प्रत्यबोधयत्, प्रति अधिकं बुध अवगमने इति धातोः ऋजन्त रूपं लङ् लकार प्रथम पुरुष एकवचनम्। प्रत्यबोधयत् प्रति अधिकं बुध अवगमने इति धातोः ऋजन्तः शब्द रूपं लङ् लकार प्रथम पुरुष एकवचनम्। तर्हि एतावत्पर्यन्तं 74 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। एकवारं अस्य श्लोकस्य पारायणं करोमि, अनन्तरं वर्गस्य समापनं भवति। सोपश्यत् प्रणिधानेन सन्ततेस्तम्भकारणं भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत्। अस्तु, अस्मिन् सन्दर्भे कोऽपि संशयः अस्ति वा, शङ्का अस्ति वा, कृपया प्रष्टुं शक्नुवन्ति। अनन्तरं वयं समापयामः। संशयः अस्ति वा? एकः संशयः महोदय, अहं वदतु। किञ्चित् रिलेटेड् अस्ति सम्बन्धितः। गद्यमध्ये अपि अनुस्वारसन्धेः अनन्तरं तद् भवति सर्वदा? न, गद्यमध्ये सर्वदा न भवति। So this is optional सन्ति. So when we are doing a shloka, when we are doing when we are reading a text, we don't do the parayanam of the shloka, right? We just go on reading again and again. So but when we are doing a shloka, it incorporates the chandas. So when we are having a chandas, so it has to be spoken in a particular way, and that is the reason we are. I am stressing upon the Parsavarna Sandhi more. So when we are doing a Parayanam of Gita or Parayana is recitation, whereas reading is different. Yeah, reading is different. Parayanam is also more or less the same thing. Recitation. We are what we are doing is Parayanam only. We are not reading the shloka. Sopashyat pranidhanena santate sambhakaranat iti reading, but we are chanting a shloka. So that is why we can call it a Parayanam. धन्यवादः महोदय, एका शङ्का अस्ति। एनं
मकारान्त इदं शब्द वा? आम् आम् उसमें मकारान्त इदं शब्दः तस्य द्वितीया विभक्तौ एकवचनं प्रथमा पुल्लिङ्ग शब्द। विभक्तौ अयं शब्द अस्ति। प्रथमा विभक्ति अयं शब्द, द्वितीया विभक्तौ अयम् इत्युक्ते यः, हिंदी में यह ऐसा यह। दिस हाँ, अब दूसरा है इसको। को, हाँ, तो My Hindi is not that good, but still इसको। हाँ, इनम, एनम अथवा इमम। हाँ, एनम इनम दो रूप है उसमें द्वितीय विभक्ति। हाँ, अच्छा, धन्यवाद। एनम मकारांत इदम सर्वनाम शब्द पुल्लिंग द्वितीया एकवचन, द्वितीया विभक्तौ एकवचन। Even in Christianity, there is something called as Gregoric chants. This is also very nice to hear, like our chants. I don't have much idea about that, Bhagini, Yeah. but, they I also can only try make, and see what I know. No, Gregoric chants are very beautiful to hear also. Okay, I'll just search in the YouTube and find if I can find anything about that. Okay, तर्हि अस्मिन् श्लोके अस्मिन् वर्गे कापि शङ्का नास्ति खलु, सन्देहः न स्यात् इति मन्ये। तर्हि वर्गं समापयामः। धन्यवादः। धन्यवादः, बहु सम्यक् आसीत्। धन्यवादः। धन्यवादः। सर्वेषां स्वागतं करोमि। धन्यवादः महोदय। धन्यवादाः। धन्यवादः।